आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतासो उद्भिदः देवानो यथा सदवृद्धे असन्न रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यजूयतां देवा बड़ा गणेश देवानागुं सख्यमुपसेदिमाभयं देवान आयुः प्रतिरन्तु जीवसेतां पूर्वया निविदाहुमहे भगं मित्रमदितिं दक्ष अर्यमण वरुणगुं सोममश्विना सरस्वती नः सुभगामयस्कर तन्नो बातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं धृष्ण्यायुवं मातमि जगतस्तस्तु सरस्वतीं धियं जिन्वमवसेहु वयं पूखानो यथा यशुन वायुरध तीन अच्छा हाँ पूखा ठीक है स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामरुतः सुवन्यावानो विदधे कुयग्मयः अग्निजुहा मनवः सूरचक्षसो विश्वेनो देवा गमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैस्तुष्टुवांशस्तनोभिर्भ्यसे महि देवहितं शतमिन्नु शरदो अन्ति देवा यत्रा न शक्राजरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिकतोः अदितिर्दौरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवादितिः पञ्चजना अदितिर्जातमदितिर्द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधीयतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यो सुशान्तिर्भवतु श्रीमन्मागणाधिपतये नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवता स्थानदेवताभ्यो नमः वाणी हिरण्यगर्भाभ्यां नमः श्रीलक्ष्मी नारायणाभ्यां नमः श्री उमा महेश्वरा सचिपुरंदराभ्यां नमः माता पितृचरणकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः निर्विघ्न सुमुखस्तैकदन्तश्च कपिलो गजकर्णक लंबोदरस्य विकटो विघ्ननाशो विनायक धूम्रकेतुर्गुणाध्यक्षो बालचंद्रो द्वादशैतानि नामानि यपटे शृणुयादपि विद्यारंभे वाये च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्य शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिषितार्थसिद्ध्यर्थं पूजितो यः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी सर्वदा सर्वकार्येषु नास्ति तेषां अमङ्गलं येषां हृदिस्थो भगवान् मंगलाय तनोहरि तदेव लग्नं सिद्धिं तदेव चंद्रं तदेव विद्याबलं दैवलं तदेव लक्ष्मीपतेन्द्रेन्द्रक्ष्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां येषाम् इन्दिवरस्याम्बो हृदयस्थो जनार्दन यत्र योगेश्वर कृष्णो यत्र पार्थो तत्र श्रीविजयो भूतध्रुवानि तिर्मतिर्मम सर्वेष्वारम्भकार्येषु त्रयस्त्री देवादिशन्तु न सिद्धिं ब्रह्मेशा न जनार्दना विनायकं गुरुं भानुं ब्रह्म विष्णुमहेश्वरान् सरस्वतीं प्रणम्य सर्वकार्यासिद्धये सर्वकार अपसर्पन्तु ते भूता ये भूता
भूमि संस्था ये भूता विघ्नकर्तारस्तेन सन्तु उपक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषाम् अविरोधेन पूजा कर्म यदत्र संस्थं भूतं स्थानमाश्रित्य सर्वतः स्थानं त्यक्त्वा तत्सर्वं यत्र तं भूतप्रेतपिशाचाद्यापक्रामन्तु राक्षसा स्थानात् स्वतन्त्रं स्वीकरोमि भूतानि राक्षसा वापि यत्र तिष्ठन्ति केचन ते सर्वे गच्छन्तु पूजा कर्म एतैर्मन्त्रैः सर्वदिक्षु वामपादेन भूमिं पिबारम् उदकस्पर्श ततः वामभागे पूजार्थलपूत तत्र वरुणावाहनं तत्त्वायामि ब्रह्मणा वन्दमानो सदा शास्त्रे यजमानो हविर्भिः यजमानो वरुणे अबुद्धर्षगुं मकरस्थं पाशस्थं अम्बसां पतिमीश्वरम् आवाहे प्रतिशीषं वरुणं यादसां प्रतिभों भूर्वास्वस्मिन् कलशे वरुणं साङ्गं सपरिवारं सायुधम् आवायामि स्थापयामि प्रतिष्ठापनं मनो ज्योतिर्जुषतां माद्यस्य बृहस्पतिर्यज्ञमिमन्तनोत्वरिष्टं यज्ञगुं सहिमं ददातु तामो प्रतिष्ठा वरुणाय नमः वरुणः सुप्रतिष्ठो प्रतिष्ठाप्य ओं भूर्भुवस्व वरुणाय नमः सर्वोपचारार्थे गन्धात् पुष्पाणि समर्पयामि इत्यादि पंचोपचारे संपूज्य तत्त्वाय अनेन पूजनेन वरुण प्रियतां तथा नामिका कलशं सृष्टा मंत्रयत् कलशस्य मुखे विष्णु कंठे रुद्र मूले तत्सौरम्मा मध्ये मात्रे कुक्षौ तु सागरा सर्वे सप्तदीपा सुंदरा ऋग्वेद यजुर्वेद सामवेदो अंगैश सहिता सर्वे कलशां समास्ता गायत्री चात सावित्री शांति पुष्टि आयान्तु मोक्षां दर्थं नर्मदे सिंधु कावेरी जलसिंध ब्रह्मांडोदर तीर्थानि करे श्रेष्ठानि ते रवे तेन सत्येन मे देव तीर्थं देहि ततो पूजनं पूर्वे ऋग्वेदाय नमः दक्षिणे यजुर्वेदाय नमः पश्चिमे सामवेदाय नमः उत्तरे कलशमध्ये पांपते संपूज्य गायत्र्या दिव्यो कलशदेवता पंचोपचारिरभ्यर्च कलशं प्रार्थे देवदानव संवादे मध्यमाने उत्पन्नो सिद्धा कुंभो विधृतो तत्त्वे सर्वतीर्थानि देवा सर्वे त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठा शिव स्वयं तमेवासि विष्णुत्वं च प्रजापति आदित्या वसवो रुद्रा विश्वे देवा त्वयि तिष्ठन्ति सर्वेऽपि यतः काम तत्प्रसादादिवां पूजां कर्तुमे जरुद्भव सान्निध्यम् अंकुशमुद्रया सूर्यमंडला सर्वान् तीर्थानि आवाह्यवम् मत्स्यमुद्रयाच्छाद्यवम् इति मूलेन अष्टवारं वैमन्त्र्य तस्मादुदकादुदकं गृहीत्वा पूजा द्रव्याणि तां पुनः स्वल्पोदकमादाय स्वात्मानम् अपवित्रो वा सर्वावस्थां यस्वरिपुंडरीकाक्षं सभाया आपो इष्टामयो भुवस्थान ऊर्जे दधातन महेरणा यो व शिवतमो तस्य भाजयते अनौषधिरिवमातर तस्मा रंगमावोश्चक्षायन्त आपो पश्चात् कलशकुम्भमुद्राम् अथ दीपपूजनम् अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिज्योतिः सूर्य स्वाहा अग्निवर्चो ज्योतिर्वर्च सूर्यो वर्चो ज्योतिर्वर्च ज्योतिः सूर्यः सूर्यो ज्योति स्वाहा भूर्भुवः स्वः दिवस देवताय नमः आवाहयामि सर्वोपचारार्थे गन्धात् पुष्पाणि नमस्करोमि भो दीपदेवरूपस्थं कर्म साक्षी यावत् पूजा समाप्ति स्यात् तावदत्र अनेन पूजनेन दीपदेवता शंखपूजनं शंखे जलपूर्णं शंखं चन्द्रात् वरुणं च पृष्ठे प्रजापति विद्यादग्रे गंगा त्रैलोक्ययां तीर्थानि वासुदेवस्याज्ञया शंखे तिष्ठति वीरेन्द्रा तस्मात् शंखम् अग्नि ऋषिः पवमान पाञ्चजन्य पुरोहिता तमीमहे महा उपयाम गृहीतोऽग्ने त्वा एकते योनिरग्ने त्वा भूर्भुवः स्वः शंखस्य देवताय नमः आवाहयामि सर्वोपचारार्थे गन्धात् पुष्पाणि नमस्करोमि त्वं पुरा सागरोत्पन्नो विष्णुना नमिता सर्वदेवैश्च पाञ्चजन्यं पाञ्चजन्याय विद्महे पापमानाय धीमहि तन्नः शंखमुद्रां घण्टापूजनम् आगमार्थं देवानां गमनार्थं तु घण्टानादं प्रगुर्वित पश्चात् घण्टां सुपर्णो शिखर्त्मान् श्रीविते शिरो गायत्रं चक्षुर्धरे तोमात्मा छन्दां सिंहान् यजुगुंसिनां सामतीर्थं यज्ञं पुत्रं धिष्ण्याः सपाः सुपर्णो शिखर्त्मान् दिवङ्गसस् भूर्भुवः स्वः घण्टस्थाय गरुडाय नमः आवाहयामि सर्वोपचारार्थे गन्धात् पुष्पाणि नमस्कर
करोमि गरुडमुद्रां ॐ लम्बोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रम् उद्यद्दिवाकरनिभोज्जलकान्तिकान्तं विघ्नेश्वरं नमस्ते गणपते त्वमेव गणपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो गृच्छेभ्यो गृशपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो ओम विद्युद्दाम समप्रभा मृगपतिस्कंदस्थितां भीषणां कन्या भीकरबालकेटिबलसदहस्ता विरा हस्तैश्चक्रगदाशेटिविषकं चापं गुणं तर्जनीं बिभ्राणमनलात्मिकां सुतरां दुर्गां अम्बे अम्बिके अम्बालिके नमानयति कश्चन स्वसतश्लोका सुभद्रिकां कां हिरण्यवर्णां हरिणीं सुवर्णरक्तसजां चन्द्रां ऋणीं लक्ष्मीं जातवेदो महालक्ष्म्यै नमः श्रीमन्मा गणाधिपाय नमः ध्यानं ध्यानान्ते आवाहनं सहस्रशीरेखा पुरुष सहस्राक्ष सहस्रपात आगच्छ देवदेवेश तेजोराशे जगत्पते क्रियमाणां मया पूजां गृहाण गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः आवाहनं समर्पयामि आसनं पुरुषै वेदगुं सर्वं यद्भूतं च भाव्यं माहुताक्तशेषानो रम्यं सुशोभनं दिव्यं सर्वसौख्य आसनं च मया दत्तं गृहाण परमेश्वर गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः आसनं समर्पयामि पाद्यं एतावान् ज्यायांश्च पुरुषपादोश्च विश्वाभूतानि त्रिपादश उष्टोदकं निर्मलं च सर्वसौगन्धसंयुतं पादप्रक्षालनार्थाय दत्तं ते गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः पाद्यं समर्पयामि अर्घ्यं त्रिपादोर्धौदपुरुषपादोस्येह ततो विखङ्गक्राम शासनानशनयाभिर्घ्यं गृहाण देवेश गन्धपुष्प ताम्रपात्र फलतो गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः अर्घ्यं समर्पयामि आचमनीयं ततो विराट जायत विराजो अधिपुरुषा सजातो भूमिमथो पुरा सर्वतीर्थ समायुक्तं सुगन्धिं निर्मलं जलम् आचम्यतां मया दत्तं गृहीत्वा गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः आचमनीयं समर्पयामि स्नानं तस्मात् दिग्गा सर्वभूता संभृतं पशुस्तां चक्रे वायव्यवनारण्याग्राम्यावसजे गंगा सरस्वती देवापयस्मि स्नापितोऽसि मया देव यत शान्तिं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः स्नानं पयस्नानम् ॐ पयः पृथिव्यां पयो खदीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशासन् गणेशाम्बिकाभ्यां नमः पयस्नानं पयस्नानान्ते शुद्धोदकस्नानम् ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्वा श्वेतः श्वेताक्षौ रुणस्ते रुद्राय पशुपतये कर्णायां महाबलिप्ता रौद्रा पार्जन्याः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि दधिष्ण ॐ दधिक्राम्नो अकारिशं ज्येष्ठो रससवाजिना सुरभिनो मुखाकरत्प्रणआयुगुं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः समर्पयामि दधिस्नानान्ते शुद्धो ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्तासिनः श्वेतः क्षैरुणस्ते रुद्राय पशुपतये कर्णाय महाबलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि घृतस्नानं ॐ घृतं मिमिक्षे घृतमसयोनि घृते श्रुतो घृतम् अनुस्वधमापमादय स्वाहा कृतं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धो ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते कर्णायां महाबलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानं शुद्धोदकस्नानान्ते आचमनीयं जलं मधुस्नानं ॐ मधुबातारितायते मधुक्षरन्ति सिन्धव माद्धीर्णः सन्तोषधि मधुनक्तमुतोषसो मधुमुत्पा मधुद्यौरस्तु न पिता मधुमान्नो
मधुमाहस्तु सूर्यमाधिर्गावो गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः मधुस्नानं समर्पयामि मधुस्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय कर्णायां मावलिप्ता रौद्रा नभो रूपाः महालक्ष्म्यै नमः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि तथा शर्करा स्नानम् ओम अपागुं रसमुद्धय सगुं सूर्ये सन्तगुं समाहितम् अपागुं रसस्य गृहीतोषीन्द्राय त्वां जुष्टं गृह्णामि शते यो निरिन्द्राय त्वां गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शर्करास्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते कर्णायां मावलिप्ता रौद्रा नभो रूपाः पार्जन्याः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ओम पंचनद्यः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पंचधासो देशे गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः पंचामृतस्नानान्ते शुद्धोदकस्नान ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः रुणस्ते रुद्राय पशुपतये कर्णायां नभो रूपाः पार्जन्यः महालक्ष्म्यै नमः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ओम त्वां गन्धर्वाकनस्त्वाम् इन्द्रस्त्वां बृहस्पतिस्त्वाम् ओषधि सोमो राजा विद्वान् दक्ष्मात् गणेशाम्बिकाभ्यां नमः गन्धोदकस्नानान्ते शुद्धोदकस्नानं ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो पशुपते कर्णायां मावलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि स्नानान्ते शुद्धो ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय पशुपतये कर्णायां नभो रूपाः पार्जन्याः गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः शुद्धोदकस्नानम् उद्वर्तन ओम अगुंसुनाते अगुंसुः पृच्छतां परुखा परो गन्धस्ते सोमो तुमदाय रसोच्युतः उद्वर्तन स्नानं समर्पयामि तत् शुद्धोदकस्नानम् ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्ताश्विनः श्वेतः श्वेताक्षो रुणस्ते रुद्राय कर्णायां अवलिप्ता रौद्रा नभो रूपाः गणेशाम्बिकाभ्यां नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते आचमनीयं जलम् ओम गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तां यो श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनम् ओम अक्षन्नमी मदन्तयव प्रिया धूषतास्तोषदशभानुभोग्रानविष्टयामति योजान् अक्षतां च सुरश्रेष्ठ कुङ्कुमाक्ता मया निवेदिता श्रीश्चते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्याप्तम् इष्टन्निखानां भौमहि सर्वलोकं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः पुष्पाणि समर्पयामि नमो बिल्मिने च कवचिने च नमो भर्मिणे च करुतिने च नमः दुन्दुभ्याय च अनन्याय च काण्डात् प्ररोहन्ति परुखा परुषस्परि एवानो दुर्गे प्रतनो सहस्रे इदं विष्णुर्विचक्रमेते दामिदहे पदं समूढमुष्पां सुरेश्वाहा महालक्ष्म्यै नमः उत्तरे निर्माल्यं विसृज्य पुनः गन्धापुष्पैः सम्पूज्य यथाभिषेकम्
नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव छाना हुआ है त्वं साक्षात् आत्मासि ऋतं वच्मि सत्यं वच्मि अवतं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवदक्षिणात्तात् अवचोर्धात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि शमन्तास्तं वाङ्मयस्तं चिन्मयस्तं आनन्दमयतं ब्रह्ममयतं सच्चिदानन्दात् तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयो श्री सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं त्वयि लयमेष्यति सर्वं त्वयि प्रत्येति तं भूमिरापो अनलो निलो नभातं चत्वारि वाक्पदानि तं गुणत्रयातीता तं अवस्थात्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुं तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चंद्रमास्तं ब्रह्मभूर्गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरार्धेन्द्रहितं तारेण रुद्धम् एतत्त्वम् अनुस्वरूपं ककार अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिशैषा गणेश विद्या गणकरिषे निचिद्गायत्री गणपतिर्देवता ओं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरस्तं पाशमं च वरदं हस्तैर्बिभ्राणं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पै भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्ट्यादो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिना नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्ते स्थूलम्बोदराय एकदन्ताय विघ्ननाशिने सुहृताय श्रीवरदमूर्तये नमः। ओम सर्वे वै देवा देवतस्तु काशित्वं महादेवीति सावृतहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् अहमानन्दानानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पंचभूतानि पंचभूतानि अहमखिलं जगद्वेदोऽहं विद्याहम् अविद्याहम् अजाहम् अनजाहम् अधस्तिर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहम् आदित्ये ऋतुंसि देवैः अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणम् अहं दधामि द्रविणम् अविस्मते सुप्राप्येजमानाय शृण्वते अहं राष्ट्रीयसंगमनि वसूनां जगदिशे प्रथमायज्ञानाम् अहं सुबे पितरमस्य मूर्धन् य एवं वेद सदैव सद्भावनोति ते देवा ब्रुवन्नमो देव्यै महादेव्यै शिवाय सत्तं नमः नमः प्रकृत्यै भद्राय नियता तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलजुष्टां दुर्गां देवीं शरणं प्रपद्यामि असुरान्नाश्रयत्रे ते नमः देवीं वाचमजनयन्त देवास्तां विश्वरूपा सा नो मन्द्रे समूर्जं दुहाना धेनुर्भागस्मानपसुस्ते तु कालरात्रिं ब्रह्मसुतां वैष्णवीं सरस्वतीमदितिं दक्षद्वितरं नमाम पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी अदितिर्यजनिष्ठदक्षया दुहिता तव तां देवान्नुजायन्त भद्रामृतबन्धव कामो योनि कमला वज्रपाणिर्गुहा सा मातरिष्वा पुनर्गुहा सकला माया च पुरुच्चैषा विश्वमातादिविद्योमयी सा शक्ति सा विश्वमोहिनी पाशां धनुर्बान्धरा महाविद्यायै एवं वेद सशोकं तरति नमस्ते अस्तु भगवती मातरस्पान् पाहि सर्वतः सैषाष्टोपसवा सैषा द्वादशादित्या सैषा विश्वे देवाः सोपाश्च सैषा यातु दानासुरा रक्षांसि पिशाचा यक्षा सिद्धा सैषा ब्रह्म विष्णुरुद्रूपिणी सैषा प्रजापतीन्द्रमनवा सैषा ग्रह नक्षत्र ज्योतिषी कला काष्ठाधिका तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिप्रदायिनीं अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां भीतिहोत्र समन्वितम् अर्धेन्दुलहितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतया ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशया वाङ्माया ब्रह्म
षष्ठं भक्तसमन्वितं सूर्यो वाम श्रोत्रबिन्दु संयुक्तार्ततीयक नारायणेन सम्मिश्रो वायुश्च विच्चेन वारण पुनस्यात् महदानन्ददायक ऋत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभां पाशाङ्गधरां सौम्यां वरदा त्रिनेत्रां रक्तवसनां भक्तकामदुघां भजे नमामि त्वां महादेवी महाभयविनाशिनीं महादुर्गा प्रशमनीं महाकारुण्य यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मात् अज्ञेया यस्या अन्तो न लभ्यते तस्मात् अनन्ता यस्या लक्ष्यं तस्मात् अलक्षा यस्या जननं नोपलभ्यते तस्मात् अजा एकैव सर्वत्र वर्तते तस्मात् एकैव विश्वरूपिणी तस्मात् नैका उच्यते अज्ञेया अनन्ता लक्षा जानैकेति मंत्राणां मातृका देवी शब्दानां ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा तां दुर्गां दुर्गमां देवीं दुराचार विघात्रीं नमामि भवभीतोऽहं संसारार् इदम् अथर्वशीर्षं यो अधीतेश पंचतर्वशीर्ष इदम् अथर्वशीर्षमज्ञात्वायुर्चां स्थापयति शतलक्षं प्रदत्त्वापि स्वर्चा सिद्धिं न शतमष्टोत्तरं चास्य पुरश्चर्या दशवारं पठेद्यस्तु सद्य पापे महादुर्गाणि तरति महादेव्या प्रसादता सायमदीयानो दिवसकृतं पापं प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो निशीते तुर्यसन्ध्यां जप्त्वा वाक्स्थितिर्भवति नूतनायां प्रतिमां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठां जप्त्वा प्राणानां भौमा शून्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति ओम मनोजो ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नसजां चन्द्रां मृडं लक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणाम् अस्य पूर्वामृतमध्यां हस्तिनाद श्रियं देवी भवये श्रीर्मां देवतां कां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रं गलितं तृप्तां तर्पयन्तीं पद्मेशितां तामिव चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणम् अलक्ष्मीर्मेन सतां त्वां वृणयादित्यवर्णे तव शोधिजातो वनस्पतिस्तव वृक्षो तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या उपैतु मां देव सखा कीर्तिश्च मणिना सह प्रादुर्भूतो कृत्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीम् अभूतिमा समृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामिव मनसा काममाकुतिं वाचा सत्यमसीमयि पशूनां रूपमुन्यस्य मयि श्रीकर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नित्यदेवी मातरं श्रियं आरद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्मवालिनीं चन्द्रां हिरण्यलक्ष्मीं जातवेदो आरद्रां यकर्णीं व्यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यलक्ष्मीं जातवेदो ताम् आवह जातवेदो लक्ष्मीं ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नसजां चन्द्रां हिरण्यलक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीं मनपगाविनीं यस्यां कामस्वं पुरुषाणाम् अस्य पूर्वामृतमध्यां हस्तिनाद श्रियं देवी भवये श्रीर्मां देशितां कां स्वस्मितां हिरण्यप्राकाराम् आरद्रं जलतिं तृप्तां तर्पयन्तीं पद्मेशितां तामिव चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेन सतां तां वृणयादित्यवर्णे तव शोधिजातो वनस्पतिस्तव वृक्षोत बिल्वातस्य फलानि मायान्तरायाश्च बाह्या लक्ष्मी उपैतु मां देव सखा कीर्तिश्च प्रादुर्भूतो सुराष्ट्रेऽस्मि कृत्यं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीम् अभूतिमसमृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्णीं ईश्वरीं सर्वभूतानां तामिव वाचा सत्यमसीमयि पशूनां रूपोऽन्यस्य मयि श्रीश्रयतां यशा कर्दमेन प्रजाभूता मयि सम्भवकर्दमा मातरं पद्ममालिनीमापसृजन्तु स्निग्धानि चिक्लीत नीचदेवी मातरं श्रियं वासय मे कुले पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यलक्ष्मीं जातवेदो मावह
आर्द्रां व्याकरणव्यष्टिं सुवर्णां सूर्यां लक्ष्मी जातवेदो मा वह तां मा वह जातवेदो लक्ष्मी यस्यां हिरण्यं शुंगाबोधास्वस्वान् विद्येयं यः शुचि प्रयतो भूत्वा जुहुयात् सुप्तं पंचदशर्चं च श्रीकाम शतकं जपे श्रीकाम ओम हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां हिरण्यलक्ष्मीं जातवेदो मा वह तां मा यस्यां हिरण्यं विन्देयं कामस्वम् अस्य पूर्वामृतमध्यम् अस्ति नाथ प्रबोधिनीं श्रियं देवपवये श्रीर्मां तान् सोऽस्मितां हिरण्यप्राकारम् आर्द्रं गलतिं वृत्तां गर्भयन्तीं चन्द्रां प्रभासां यशसा श्रियं लोके देवजुष्टामुदारां तां पतिं शरणं लक्ष्मीर्मेण सतां तां प्रियादित्यवर्णे तव शोधिजातो वनस्पतिस्तव तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतो कृत्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमस्मृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिणीमीश्वरीं सर्वभूतानां तां मनसा काममाकुतिं वाच सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्रेयतां यशा कर्दमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनीं आपास्त्रजन्तु स्निग्धानि चिक्लित निचदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यलक्ष्मीं जातवेदो आर्द्रां व्याकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यलक्ष्मीं जातवेदो मा वह तां मा वह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावोदास्वस्वान् विद्ये पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयात् सुक्तं पंचदशर्चं च श्रीकाम शततं जपे श्रीकाम ओम श्रीरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां हिरण्यलक्ष्मीं जातवेदो तां मा वह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं एवं गामस्वं पुरुषानहम् अस्य पूर्वामृतमध्यामस्ति नाद कांसोस्मितां हिरण्यप्राकाराम् आर्द्रां जलधिं द्रवतां तर्पयन्तीं पद्मेषितां पद्मवर्णां तां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेण शतां तां वृणेयादित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वा तस्य फलानि मायान्तरायाश्च बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरा कृत्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमस्मृद्धिं च सर्वान् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिष्यिणीमीश्वरीं सर्वभूतानां तां मनसा काममाकुतिं वाच सत्यमसीमयि पशूनां रूपमन्यस्य मयि श्रेयतां यशा कर्दमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपास्त्रजन्तु स्निग्धानि चिक्लित निचदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यलक्ष्मीं जातवेदो आर्द्रां व्याकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यलक्ष्मीं जातवेदो मा वह तां मा वह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावोदास्वस्वान् विद्ये पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयात् सुक्तं पंचदशर्चं च श्रीकाम शततं जपेतो हिरण्यवर्णां हरिणीं सुवर्णरत्नस्यां चन्द्रां हिरण्यलक्ष्मीं जातवेदो तां मा वह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विद्येयं कामस्वम् अस्य पूर्वामृतमध्याम् हस्तिनाथ प्रबोधिनीं श्रियं देवपवये श्रीर्मां देशितां कांसोस्मितां हिरण्यप्राकाराम् आर्द्रां पद्मवर्णां तां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणम् अलक्ष्मीर्मेण शतां तां वृणेयादित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवृक्षोत बिल्वा तस्य फलानि तपसानुदन्तु मायान्तरा उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुरास्तेऽस्मिन् कृत्तिं प्रतिददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीम् अभूतिमसमृद्धिं च सर्वान् निर्दवे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां ईश्वरीं सर्वभूतानां तां मनसा काममाकुतिं वाच
च सत्यमसि मयि पशूनां रूपमन्यस्य मयि श्रीत्रयतामेषा कर्दमेन प्रजाभूता मयि सम्भव श्रियंबाशय मे कुले मातरं पद्ममालिनीम् आपासृजन्तु स्निग्धानि चिक्लित निच देवी मातरं श्रियंबाशय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां ऋणलक्ष्मीं जातवेदो ताम् यष्टिं सुवर्णां हेममालिनीं सूर्यां ऋणलक्ष्मीं जातवेदो मावहताम् आवह जातवेदो लक्ष्मीं यस्यां हिरण्यं प्रभूतं गावोदा स्वस्वान् विद्येव या शुचिव्रतो भूत्वा जुहुयात् सुक्तं पंचदशकं च श्रीकाम श्रीकाम श्रीमहालक्ष्म्यै नमः। महाअभिषेकस्नानं समर्पयामि। महाअभिषेकस्नानान्ते शुद्धोद ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्तासिनः श्वेतः ऋणस्ते रुद्राय पशुपतये कर्णायामवलिप्ता रौद्रा नभो रूपाः पार्जन्य। महालक्ष्म्यै नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते ओमंगम हरे पुलकभूषणमाश्रयन्ती मृंगांगनेव मुकुलाभरणं तमालम् अंगीकृताखिल विभूतिरपांगलीला मांगल्यदास्तु मंगलदे मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गता मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सा प्रमदामदस्कमानन्दहेतुरधिकं मधुविद्युषेऽपि सन्निषीदतु मयि क्षणमिक्षाम् इन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयन् बाह्वन्तरे मुरजितस्तृतिको हारावलीव हरिनीलमयि विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमला कालाम्बुदाली ललितो रसिकैटभारे धाराधरे स्फुरतिया मातु समस्त जगतां महनीय मूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं प्रदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधिमाथिनिमन् मय्यापते तदिह मन्थरमिक्ष मंदालसं च मकरालयकन्निकाया दद्याद्दयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशो दुष्कर्म घर्ममुपनीय चिराय नारायणः प्रणयनी नयनम् इष्टाभिशिष्टमतयोऽपि ययादयाद्रः दृष्ट्या त्रिविष्टपदं दृष्टिप्रहृष्टकमलोदरदीप्तिनिष्ठां पुष्टिं कृषिष्ट गिर्देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति करवल्लभीति सृष्टिस्थिति प्रलयकेलिशुषं तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै स्तुत्यै नमोऽस्तु शुभकर्मफल रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रिनिकेतनाय पुष्ट्यै नमोऽस्तु नमोऽस्तु नालीकनिभाननाय नमोऽस्तु दुग्धो नमोस्तु सोमावृतसोदराय नमोस्तु नारायणवल्लभाय नमोस्तु हेमाम्बुजपीडिताय नमोस्तु भूमण्डलनायकाय नमोस्तु देवादितया नमोस्तु सारंगायुधवल्लभाय नमोस्तु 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 दामोदरवल्लभाय नमोस्तु कान्ते कमलेक्षणाय नमोस्तु भूत्यै भुवन नमोस्तु देवादिभिरर्चिताय नमोस्तु नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रनन्दनानि साम्राजदान्यकानि सरोरुवाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरं संकलयन् यत्कटाक्षसमुपासना विधि सेवकस्य सकला संतनोति वचनांगमानसै त्वां मुरारि सरसिज निलय सरोजभस्ते धवलतमान् सुखगन्धमाल्य शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी दिग्हस्तिभिः कनककुम्भमुखाव सर्वाहिनी विमलता प्रातर्नमामि जगतां जननीं लोकाधिनाथ गृहिणीम् अमृता रमणे कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय माम् प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति स्तुतिभिरमु भवन्ति ते भुवि बुधभाविताशया सुवर्णधारा स्तोत्रं यत्शङ्कराचार्यनिर्मितं त्रिसन्ध्यं य पठे नित्यं स कुबेर समो भवेत् स कुबेर समो भवेत्
ओम महालक्ष्मी नमः श्रीमन् गणेशाम्बिकाभ्यां नमः शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते जलं समर्पयामि सुगन्धितैल अनुलेपनम् ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनामृतोर्मुक्षीयमामृतात् गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः सुगन्धितैलानुलेपनं समर्पयामि वस्त्रम् ओं युवा सुवासा परिवीतशौषया भवति जायमानः श्री गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः वस्त्रं समर्पयामि उपवस्त्रं समर्पयामि उपवस्त्रम् ओं सुजातो ज्योतिषा सहस्रम् गणेशाम्बिकाभ्यां नमः उपवस्त्रं समर्पयामि उपवस्त्रान्ते जलं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सहजं पुरस्तात् आयुष्यमग्रं प्रतिमञ्च सुग्रं यज्ञोपवीतं श्रीमन्मागणाधिपतये नमः यज्ञोपवीतं समर्पयामि यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि ततः गन्धं गन्धद्वारां दुराधर्षां नित्यपुष्टां ईश्वरीं सर्वभूतानां तामियो श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः चन्दनं समर्पयामि चन्दनान्ते अक्षतान् ओम अक्षन्नमी मदन्तयव प्रिया धूषत सवानवप्राणविष्टयामति योजान् अक्षतांश सुरश्रेष्ठ कुङ्कुमाक्ता मया निवेदिता भक्त्याग्रहाणं गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः अक्षतान् समर्पयामि अक्षतान्ते तिलाक्षतान् ओं व्रीहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुदकाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नमश्च मे श्यामाकाश्च मे मसूराश्च मे यज्ञेन ओं गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः तिलाक्षतान् समर्पयामि तिलाक्षतान्ते कुंकुम सिंदूरिव प्राग बोलो धूरिव प्राग्धने गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः सिंदूरं समर्पयामि ऐरिव भोगैः परेति बाहुञ्जाया हेतिं परिबाधमाना हस्तघ्नो विश्वाभयुनानि विद्वान् पुमान् पुपाग्निशं परिपात महालक्ष्मी नमः गणेशाम्बिकाभ्यां नमः नाना परिमलद्रव्याणि समर्पयामि नाना परिमलद्रव्यान्ते पुष्पाणि यत्पुरुखं व्यदधु कतिधा विकल्पयन्न मुखं किमस्यासित किं बाहु किमूरुपादा माल्यादीनि सुगन्धीनि मालित्यादीनि वै प्रभो मया नीतानि पुष्पाणि पूजार्थं गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः पुष्पाणि पुष्पमालां समर्पयामि पुष्पमालान्ते बिल्वपत्राणि ओं नमो बिल्विने च कवचिने च नमो भर्मिणे च वरुथिने च नमः दुन्दुभ्याय च अनन्याय च श्रीमन्मागणाधिपाय नमः बिल्वपत्राणि समर्पयामि बिल्वपत्रान्ते दुर्वाङ्कुरान् ओं काण्डात् प्ररोहन्ति एवानो दूर्वे प्रतनो शास्त्रेण शतेन च दुर्वाङ्कुरान् समर्पयामि श्रीमन्मागणाधिपाय नमः उमापुत्राय नमः अग्नासनाय ईशपुत्राय नमः सर्वसिद्धिप्रदाय नमः एकदन्ताय युववक्त्राय नमः मूषकवाहनाय नमः कुमारगुरवे नमः श्रीगजाननाय नमः दुर्वाङ्कुरान् समर्पयामि दुर्वाङ्कुरान्ते तुलसीदलम् इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्तपात् तुलसीदलं समर्पयामि श्री गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः तुलसीदलान्ते ये बाद में चढ़ाओगे तांबूलम अच्छा भोग लगना ओम धूरसी धूर्वधूर्वन्तं धूर्वतं योस्मान् धूर्वति तं धूर्वयं वयं धूर्वा महादेवानागुं षष्ठमं देवहूतमं मा वनस्पतिरसोद्भूतो गन्धाढ्यो गन्धोत्तमाग्रे सर्वदेवानां धूपोऽयं धूपमाघ्रापयं प्रत्यक्षदीपं चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वाश्च प्राणसम्मुखादग्नि गणेशाम्बिकाभ्यां नमः महालक्ष्मी नमः दर्शयामि
हस्तो प्रक्षाल्य नैवेद्यं पुरतः संस्थाप्य तुलसीदलेन बिल्वपत्रेण पुष्पेण आच्छाद्य गायत्री मंत्रेण एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति महालक्ष्मी विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय पंचप्राणेभ्यः ततो धेनुमुद्रां या आसीदन्तरिक्षगुं श्रेष्ठोर्जौः समवर्तता पद्भ्यां भूमिदिशा श्रोत्रा तथा लोकां धेनुमुद्रया प्रतिकृत्य ग्रासमुद्रया सन्तर्प्य तालित्रयं पुनराचमनीयं त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मध्ये मध्ये पानी उत्तरापोषणम् अग्रप्रक्षालनं मुखप्रक्षालनं पादप्रक्षालनं जलं करोद्वर्तनार्थे चन्दनम् अगुंसुनाथे अगुंसो व्रजतां परुखा परु गन्धस्थे सोमतो मदाय रसो करोद्वर्तनार्थे चन्दनं समर्पयामि ऋतुफलम्। ओम याः फलिनिर्या फला पुष्पायाश्च पुष्पिणी बृहस्पति प्रसृतास्तान्नो मुञ्चन् इदं फलं मया देव स्थापितं तेन मे सफलावाप्तिर्वै जन्मने ऋतुफलान् समर्पयामि श्रीगणेशं गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः। ऋतुफलान्ते ताम्बूलं यत्पुरुषेण हविखा देवा यज्ञमतन्न तब सन्तोषासीदाज्यं गृह्णीतः शरदभिः सप्ता ओम हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक सदाधार पृथिवीन्द्यामुते मां कस्मै देवाय हिरण्यदर्पदक्षिणां समर्पयामि गणेशाम्बिकाभ्यां नमः। हिरण्यदर्प ये जो लक्ष्मी के 108 नाम निकाल सकते हो इसमें नहीं है, वो नहीं है ब्रह्म नित्य। हाँ ओ कमल लाल। ओम कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं महालक्ष्म्यै नमः। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं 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 कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितै अकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैर अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयाया। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं
कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गिते प्रथमं पात्रमकृत्यं दयाया कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं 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 कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं दयाया कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै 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 अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय कमले कमलाक्षवल्लभे त्वं करुणापूरतव अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं दयाया कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं दयाया कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्ग अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं दयाया कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितै प्रथमं पात्रमकृत्यं दयाया कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मामकिञ्चनानां प्रथमं पात्रं कमले कमलाक्षवल्लभे
त्वं करुणापूरतरङ्गितेन पाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्ष मामकिञ्चनानां प्रथमं पात्रमकृत्यं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेन अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र प्रकृतिं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे प्रथमं पात्र प्रकृतिं लक्ष्मी को चढ़ा लक्ष्मी अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिमं दयाया कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिमं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिमं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृतिं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्रं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मामकिञ्चनानां प्रथमं पात्र कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितेरपाङ्गे अवलोकय मां महालक्ष्म्यै नमः कमलपुष्पं समर्पयामि। ये कौन सा है? मसी पूजनम बोले, इसमें नहीं होगा। महाकाले नमः। ओम कालिके जन्मातर्मश्रूपेण वर्तसे उत्पन्ना त्वं त्रिलोकानां व्यवहारप्रसिद्धये या कालिका रुधरा सुगन्ध्या भक्ति समस्यैर्व्यवहारदक्षैः जनानां भयहारिणी च सा लोकमाता मम सौख्यदास्तु। ओम श्री महाकाली नमः। बोलो वंदे बंदारु बंदारु बोलो वंदे बंदारु माला विश्वमधुकरी रोहोद्वयेया श्रियं निशिक्षादर्शं भवाया विश्वामरेन्द्र पदवी प्रमदान दक्ष मानुहेतुरधिकं मधुविद्विषोऽपि ईशन् निशीलतमयी क्षणवीक्षणात् वीरवरोदर सहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्द
आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितिकनीकपक्षनेत्रं भूते भवेन्मङ्गलं सतत्तर विक्रम संवत 77 है 77 कामप्रवलो विकटाक्षमाला कल्याणमामरुमे कमलालयाया कालं उदालितो रसिकेटभारे कालधरे स्मृत्या जगन्नेव मातु समस्तगतां महनीयमूर्तिर्भद्राणि मे दृशभार्गवनन्दनाय प्राप्तं पदं तमतकल्पयत्प्रभावान् मङ्गलराजमधुमाधिमन्मतेन मय्यापतितदेवमन्तर्वीक्षणार्थं मन्दासं समकरालयकन्यकाय दद्यादयानुपूर्णो निरनुरायां किञ्चन विघ्नं शरणे दुष्कर्म घर्ममपनीय चिराय दूरम नारायण प्रणयनी नयनाम्बुवाः इष्टाविशिष्टमतयोऽपि ययादयात्र दृष्ट्या त्रिविष्टपदं सुलभं जयन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्टमम पुष्करविष्टराया गिर्देवतेति करुणध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिर्माणं नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु सारंगायुधवल्लभायै नमोस्तु संकेतवन्दनायै नमोस्तु विष्णुरसिस्थितायै नमोस्तु लक्ष्मी कमलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरर्चितायै नमोस्तु नन्दातुलवल्लभायै संपत्कराणि सकलेन्द्रियनन्दनानि रामराजदान सरसिगनिलये सरोजहस्ते भगवतमासुरभ्यमाल्यशोभे भगवति हरिवल्लभे मनोके त्रिभुवनभूतधरे प्रसीदमह्यं दिग्धस्ते तनुकमुपभावशिष्टा सर्वाणि विमलसागरप्राङ्गीं आदरणां जगतां कमले कमलाक्षवल्लभे तं करुणापूरतरङ्गिते रपाङ्गे अवलोकय मां किञ्चनानां प्रथमं वाक्यकृतिमन्दयाय सुवन्ति स्तुतिवीरं वीरं वां मयि त्रिभुवनमातरं रमां गुणादिकाकुन्दरभाग्यभागिनो भवन्ति ते बुद्धिभूषाविलासया सुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्गतं त्रिसन्ध्यम्यापहे नित्यं स्वकुबेरसमो भवेत् स्वकुबेरसमो भवेत् वन्दे वन्दारुवन्दारम् इन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहं मन्धुरं सिन्दूराननम् अङ्गं हरे पुलकभूषणमाश्रयन्ति लिङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारे हेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मधुविद्दिशोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिवेशमन्ना खोल के रखें दैभवेन्मम भुजङ्गशयाङ्गनाय बाह्वन्तरे मुरजितश्रुतकौस्तुभेया हारावलीव हरिनीलमयि विभाति कामप्रदा कटाक्षमाला कल्याणमावहति मे कमलालयाय
मातु समस्त जगतां महनीय मूर्तिर मय्यापते तदीयमन्थरमीक्षादं मन्दालसं चमकरालय कन्निकाया गद्यादयानुपमनोरगामुधारा स्वस्मिन् किञ्चन विरङ्गशिशौदर्शने दुष्कर्मफलोपनीयचिराय दूरं नारायणं प्रणयिनेनामुवाव इष्टाविशिष्टमतयो गिराजयात्र इष्टात्रिष्टबलं सुलभं जयन्ते दृष्टिप्रहिष्टकमलोदरदीप्तरिष्ठां पुष्टिं प्रशिष्टं दुःसर्जिष्टराया गिरिदेवतेति हरद्वयसुन्दरीति शाकम्भरीति सस्येखरवल्लभेति सृष्टिस्थितिप्रलयकेलसंस्थिताय तस्यै नमस्ते भुवनेकगुरुस्तरुणे शुद्धे नित्य नमोस्तु रमणीय गुणार्णवाये शक्ते नमोस्तु शतपुत्र निकेतनाय पुष्टै नमोस्तु पुरुषोत्तम वल्लभाय नमोस्तु नालीकनिभाननाय दुग्धोदजन्मभूते नमोस्तु सोमामृत सोदराय नमोस्तु नारायण वल्लभाय नमोस्तु हेमाम्बुज पीडिताय नमोस्तु भूमंडल नायकाय नमोस्तु देवादिदयापराय नमोस्तु सारंगाय वल्लभाय संपत्कर नमोस्तु विष्णुर्वशिष्ठाय नमोस्तु कमलालयाय नमोस्तु दामोदर वल्लभाय नमोस्तु कमलेक्षणाय नमोस्तु भूते भुवन प्रसूते नमोस्तु देवादि विरचिताय नमोस्तु नंदात्मज वल्लभाय संपत्कराणि सकलेन्द्रिय नंदनानि साम्राज्यदान निरतानि सरोरुहाक्षि तद्वंदनानि दुरिताहरणोद्यतानि मामेव मातर निशं करयन्तु सेवकस्य सकलात् संपदा संतनोति वचनांग मानसे सरसिजलये सरोजहस्ते प्रथमां सुगन्धवानि शोभे भगवति वल्लभे मनोगे त्रिभुवनभूतप्रसीदमह्यं दिग्गस्त्रीकनकुम्भभावशिष्ट सर्वाहिनी विमलचारुकुलप्रदाङ्गी प्रातर्नमामि जगतां जननीमशेष लोकादिनाथप्रेमिणीं अमले कमलाक्षवल्लभे त्वं परमापूर्णतरङ्गितेरपामे अवलोकय मां किञ्चनानां प्रथमपातमितुदयाय स्तवन्ति ये स्तुतिभिर्वन्दिरन्वां प्रेमयि त्रिभुवनमातरं नमां गुणादिका गुरुतरभाग्यभाविनो भवन्ति ते भूमिभाविताशया स्वर्णास्तोत्रं यच्छङ्कराचार्य निर्मितं गिर्देवतेति गरुडध्वज सुंदरीति शाकंभरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलसंस्थिताय तस्यै नमोस्तु भुवनेकगुरुस्तरुणे शुद्धे नमोस्तु शुभकर्मफलप्रसूते तत्ते नमोस्तु रमणीय गुणार्णवाय सत्ते नमोस्तु शतपत्रनिकेतनाय पुष्टे नमोस्तु पुरुषोत्तम वल्लभाय नमोस्तु नालीकनिभाननाय गिर्देवतेति गरुडध्वज सुंदरीति शाकंभरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरो गिर्देवतेति गरुडध्वज सुंदरीति शाकंभरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरोस्तरणे गिर्देवतेति गरुडध्वज सुंदरीति शाकंभरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये गिर्देवतेति गरुडध्वज सुंदरीति शाकंभरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये गिर्देवतेति गरुडध्वज सुंदरीति शाकंभरीति सृष्टिस्थितिप्रलयकेलसंस्थिताय
तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलये संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलये संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलये संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलये संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलये संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति थोड़ा ऐसे करके अलग गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति उसको पढ़ नहीं ये करना ऐसा गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति स्थितिप्रलयकेलिषु संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलये संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरु गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरु गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरु गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलय संस्थिताय तस्यै नमोऽस्तु भुवने गुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्ये गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति
तस्यै गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलय एक दिविदल गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिसंस्थिताय तस्यै नमस्ते भुवनैकगुरुस्वरूपिणे गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थिति प्रलयकेलिसंस्थिताय तस्यै नमस्ते भुवनैकगुरुस्वरूपिणे गिरिदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टि स्थिति प्रलय के ज्वाला मालिन्ये नमः सर्वोपचारार्थे गन्धापुष्पाणि ओम इदगुं हविः प्रजननं मे असुरशरीरगुं सर्वगणगुं स्वस्तये आत्मसनि प्रजासनि पशुसनि लोकसंज्ञवैसनि प्रजां बहुलां मे करोतन्नं पयोरेतो अग्निर्ज्योतिर्ज्योतिरग्नि अग्निवचो ज्योतिर्वचः स्वाहा सूर्यो वचो ज्योतिर्वचः ज्योतिः सूर्यः सूर्यो ज्योतिः ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवर्षाकाले खनिपत्र लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारं न याति त्वमेव माता च पिता त्वमेव बन्धु त्वमेव विद्या द्रविडं त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। महालक्ष्मी की आरती बोल सकते हो? बोलो बोल। ओम जय माता मैया जय लक्ष्मी माता तुमको निश दिन सेवत तुमको निश दिन सेवत हरे विष्णु धाता। ओम जय लक्ष्मी माता उमा रमा ब्रह्माणी तुम ही जग माता मैया तुम ही जग माता सूर्य चंद्रमा ध्यावत नारद ऋषि गाथा। ओम जय लक्ष्मी माता दुर्गा रूप निरंजनी सुख संपत्ति दाता मैया सुख संपत्ति दाता। जो कोई तुमको ध्यावत रिद्धि सिद्धि धन पाता। ओम जय लक्ष्मी माता तुम पाताल निवासिनी तुम ही शुभदाता मैया तुम ही शुभदाता। धर्म प्रभाव प्रकाशिनी भवनिधि के दाता। ओम जय लक्ष्मी माता जिस घर पे रहती सब सद्गुण आता मैया सब सद्गुण आता। सब संभव हो जाता मन नहीं घबराता। ओम जय लक्ष्मी माता तुम बिन यज्ञ न होवे वस्त्र न हो पाता मैया वस्त्र न हो पाता। खान पान का वैभव सब तुमसे आता। ओम जय लक्ष्मी माता शुभ गुण मंजे
क्षीर सुंदर क्षीरोदधि जाता मैया क्षीरोदधि जाता रत्न चतुर्दश तुम बिन रत्न चतुर्दश तुम बिन कोई नहीं पाता। ओम जय लक्ष्मी माता। महालक्ष्मी जी की आरती जो कोई नर गाता मैया प्रेम सहित गाता पूरे आनंद समाता पूरे आनंद समाता पाप उतर जाता। ओम जय लक्ष्मी माता। ओम द्यौः शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्तिरोषधय शान्ति वनस्पतयः शान्ति ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि यतो यतः समीयसे ततो नो अभयं पुरुषन्नः एन्न पशुभ्यः सुशान्तिर्भवतु। मन्त्रपुष्पाञ्जलिं हरि ओं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि सन्नतेनाकं महिमानः स्वतन्त्रत्र पूर्वे साध्याः सन्ति ते। ओम राजाधिराजाय प्रसय्यशाहिने नमो वयं वै श्रवणाय कुर्महे श्रमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो कुबेराय वै श्रवणाय महाराजाय नमः। ओम विश्वदश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत संबाहुभ्यां दमति सम्पदत्रैर्द्या वा भूमि जनयन् देव एक नाना सुगंध पुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिं ध्यान परमेश्वर विशेष एक फल रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानां अभयं कर्ता त्राता द्वै मातुर शिवा सुन्दो शर्मा भजस्तं वरं देहि वाञ्छितं वा अनेन सफलार्घेण फलदोस्तु सदा मम। विशेषार्घ्यं समर्पयामि गणेशाम्बिकाभ्यां नमः महालक्ष्म्यै नमः। अनया पूजया महालक्ष्मी गणेशाम्बिका प्रीयेतां नमः। शक्राय नमः। ओम नमः पार्वतीपते हर हर महादेव।